यस्मिन् जगत्सर्वमिदं विभाति यश्चाप्यनन्यः सकलप्रपञ्चात् तिलेषु तैलोपममास्थितं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः। अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः। यः सर्वसाक्षी तमसः परस्ताद् विभाति सर्वं किल यस्य भासा त्वामागमान्तैरपि दुर्निरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः। पुमानविज्ञाय शिवं कदाचित् दुःखस्य नान्तं समुपैति धीरः त्वां सच्चिदानन्दमयं प्रशान्तं श्रीचन्द्रमौलीश्वरमाश्रयामः। अजं पुराणं पुरुषं महान्तं मनश्वरं वाङ्मनसातिदूरं ज्ञानात्मनां हृद्यवभासमानं श्रीचन्द्रमौलीश्वरमाश्रयामः। वदन्त्यमी यत्पदमेव वेद ज्ञाते तु यस्मिन् सकलं विबुद्धं त्वां प्रत्यगात्मानमचिन्त्य शक्तिं श्रीचन्द्रमौलीश्वरमाश्रयामः। यन्निर्विकल्पेन समाधिनैव तपस्विनश्चेतसि वीतरागात् ध्यायन्ति तेजोमयमद्भुतं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः। त्रिलोचनं चन्द्रकलावतंसं गङ्गातरङ्गोल्लसदुत्तमाङ्गं स्मेरास्यमीष्टप्रदमष्टमूर्तिं श्रीचन्द्रमौलीश्वरमाश्रयामः। अपार सच्चित् सुखवारिराशिम् अनादिमध्यान्तमनन्तरूपं त्रिलोचनं नीलगलं प्रशान्तं श्रीचन्द्रमौलीश्वरमाश्रयामः। कैलासशैलेन्द्रशिरस्तटेषु नगेन्द्रपुत्र्या सह संवसन्तं विभूतिरुद्राक्षविभूषिताङ्गं श्रीचन्द्रमौलीश्वरमाश्रयामः। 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 यस्मिन् जगत्सर्वमिदं विभाति यश्चाप्यनन्यः सकलप्रपञ्चात् तिलेषु तैलोपममास्थितं त्वां श्रीचन्द्रमौलीश्वरमाश्रयामः। अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोस्त्वां सर्वभूत स्थितमात्मरूपं श्रीचन्द्रमौलीश्वरमाश्रयामः।